नमस्कार मित्राणि, शुभसन्ध्या। अद्य वयं व्याकरण अनुवाद पद्धति अथवा भण्डारकर पद्धति विषये चर्चां कुर्मः। इतः पूर्वं वयं भाषाशिक्षणस्य उद्देश्यं पुनश्च भाषाशिक्षणस्य चत्वारि कौशलानि विषये अपि अध्ययनं कृतवन्तः। ये केपि तत्सर्वं न अध्ययनं कृतवन्तः ते उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा अध्ययनं कर्तुं शक्नुवन्ति। अद्य वयं भण्डारकरविधि विषये विस्तृतरूपेण चर्चां कुर्मः, पुनश्च परीक्षा उपयोगी प्रश्नान् अपि पश्यामः। विलम्बं मा कृत्वा इदानीं प्रारम्भं कुर्मः। भण्डारकरविधिविषये जानीमः। संस्कृतशिक्षणे उद्देश्यानि त्रीणि भवन्ति: ज्ञानात्मक उद्देश्यं, भावात्मक उद्देश्यं, मनोगत्यात्मक उद्देश्यं। तथैव चत्वारि कौशलानि सन्ति। ते भवन्ति श्रवणकौशलं, भाषणकौशलं, पठनकौशलं, लेखनकौशलं। तथैव संस्कृतशिक्षणस्य अपि त्रयः विधयः सन्ति। ते च वर्तन्ते परम्परागतविधि, पुनश्च नवीनव आधुनिकविधि, पुनश्च नवीनतम उपागमाः। परम्परागतविधिविषये तु भवन्तः जानन्ति। परम्पराक्षेत्रेषु यथा गुरुकुलेषु यथा पाठयन्ति सा एव विधिः वर्तते परम्परागतविधिः वा प्राचीनविधिः। इदानीमपि गुरुकुलेषु एषा परम्परा प्रचलति। प्राचीनकाले अपि एषा परम्परा सर्वत्र आसीत्। पुनश्च नवीन नाम नूतन आधुनिकविद्यालयेषु आधुनिकयुगे यया पद्धत्या शिक्षकाः पाठयन्ति सा पद्धतिः एव वा सा विधिः एव वर्तते नवीनव आधुनिकविधिः। अस्तु, इदानीं वयं परम्परागत वा प्राचीनविधिमध्ये एकं परिवर्तनम् अभवत्। तस्मिन् विषये वयम् अध्ययनं कुर्मः। तस्य अंशः एव वर्तते भण्डारकरविधिः वा व्याकरण अनुवादविधिः। अत्र भवन्तः द्रष्टुम् अर्हन्ति परम्परागत वा प्राचीनविधिमध्ये प्रथमं सोपानं वर्तते पाठशालाविधिः वा गुरुकुलपरम्परा। परीक्षासु प्रश्नम् आगच्छति अपि। परम्परागतशिक्षायां वा प्राचीनशिक्षा इदानीं कुत्र दृश्यते? तत्र पाठशालासु दृश्यते एवं वयम् उत्तरं चेतुं शक्नुमः। पुनश्च व्याकरण अनुवादविधिः अथवा भण्डारकरविधिः। व्याकरण अनुवादविधिः अथवा भण्डारकरविधिः किमर्थं नाम द्वयमत्र अस्ति? इदानीं जानीमः। व्याकरण अनुवादविधिः इत्युक्ते किं, व्याकरण अनुवादविधिः इत्युक्ते किं, पुनश्च भण्डारकरविधिः इत्युक्ते किम्। इदानीम् एतस्य अर्थं जानीमः। पुनश्च अत्र के नियमाः सन्ति, अत्र के गुणाः सन्ति, के च दोषाः सन्ति, सर्वेषु विषयेषु अपि चर्चां कुर्मः। प्रारम्भिकसमये पश्यामः। व्याकरण अनुवादपद्धतिः वा भण्डारकरपद्धतिः इत्युक्ते किम्? व्याकरण अनुवादपद्धतिः 1835 तमवर्षस्य लॉर्ड मेकाल् द्वारा विकसितशिक्षापद्धत्याः विकसितं रूपं वर्तते। एषा पद्धतिः किम् अस्ति? भवन्तः सर्वे जानन्ति। इदानीम् अनुवादपद्धतिः पाश्चात्यदेशेषु आसीत्। तस्य आरम्भः लॉर्ड मेकाल् कृतवान्। लॉर्ड मेकाल् महोदयस्य एव शिक्षाव्यवस्थायाः एतद् विकसितं रूपम् अस्ति। लॉर्ड मेकाल् महोदय यत् पद्धतिम् आरम्भं कृतवान् तदेव तस्य विकसितं रूपम् एतद् वर्तते। रामकृष्णगोपालभण्डारकरः अस्य पद्धत्याः प्रारम्भं कृतवान्। यतोहि भवन्तः अत्र द्रष्टुम् अर्हन्ति भण्डारकः तस्य नाम्ना एव अस्ति। पूर्वं पाश्चात्यदेशे आसीत् अनुवादपद्धतिः, व्याकरण अनुवादपद्धतिः पाश्चात्यदेशे आसीत्, किन्तु भारते अस्य आरम्भः कः कृतवान्? रामकृष्णगोपालभण्डारकः। एतत् महोदय एव एतस्य प्रारम्भं भारते कृतवान्। अतः एषा पद्धतिः भारते भण्डारकपद्धतिः नाम्ना अपि प्रसिद्धः। एतस्य विषये अपि रामकृष्णभण्डारकमहोदय अपि पुस्तकद्वयं रचितवान्। प्रथमं पुस्तकमस्ति मार्गोपदर्शिका, द्वितीयमस्ति संस्कृतमन्दिरान्तप्रवेशिका। पुस्तकद्वयस्य अपि सः प्रकाशनं कृतवान् तस्मिन् काले।
प्रथमम् आसीत् मार्गोपदर्शिका, द्वितीयं संस्कृतमन्दिरान्तप्रवेशिका। परीक्षासु अपि प्रश्नः आगच्छन्ति। भारते कः व्याकरण अनुवादपद्धत्या आरम्भं कृतवान्, अथवा भण्डारकपद्धत्या अपरं नामं किम्, एतादृशः प्रश्नः आगच्छन्ति। पाश्चात्यशिक्षापद्धत्याः प्रभावः अत्र दृश्यते। संशयः एव नास्ति यत् भारतात् बहिः या शिक्षाव्यवस्था आसीत् तस्य अविकलनकलम् एव अत्र दरीदृश्यते। पाश्चात्यदेशे अपि तथैव अनुवादपद्धत्याः एव पाठयन्तः आसन् अध्यापकाः। सा व्यवस्था अपि व्याकरण अनुवादपद्धत्या दरीदृश्यते। अत्र किम् अस्ति, अनुवादः कथं भवति तस्मिन् विषये अपि अत्र उल्लिखितः अस्ति। प्रथमभाषा अस्ति संस्कृतं, संस्कृतभाषातः आङ्ग्लभाषां प्रति अनुवादं, पुनश्च आङ्ग्लभाषातः संस्कृतं प्रति अनुवादम् एवं करणीयम् इति सः वदति। अर्थात् प्रथमे किं भवति, संस्कृतमस्ति मूलभाषा, संस्कृतात् आङ्ग्लभाषां प्रति अनुवादं, पुनश्च आङ्ग्लभाषातः द्वितीयं सोपानम् आङ्ग्लभाषातः संस्कृतं प्रति अनुवादम्। एषा विधि विषये शिवराम आप्टे एकं पुस्तकमपि लिखितवान्, यस्य नाम स्टूडेण्ट् गैड् टु संस्कृत कम्पोजिशन्। भारतस्य कश्चन विशिष्ट शिक्षावित् आसीत् शिवराम आप्टे इति। सः महोदय अपि अस्मिन् विषये एकं पुस्तकं लिखितवान्, यस्य नाम अस्ति स्टूडेण्ट् गैड् टु संस्कृत कम्पोजिशन्। पद्धत्या अनुगुणं कण्ठस्थीकरणस्य अपेक्षया बोधशक्तेः जागृतकरणीयम्, अभ्यासाय अधिकं बलं ददाति च। एतस्याः विधेः किं लक्ष्यम् आसीत् नाम पद्धति अनुगुणं कण्ठस्थीकरणापेक्षया प्राचीनगुरुकुलेषु वयं पश्यामः, तत्र किं भवति, शिक्षकः गायति, छात्रः तस्य अनुकरणं करोति। तत्र व्याकरणसूत्राणां रटनम् अधिकं भवति स्म। तत्र छात्रः सम्पूर्णं सूत्रं रटनं कृत्वा एव मुखे स्थापयन्ति स्म, कण्ठस्थं कुर्वन्ति स्म। किन्तु अनुवादपद्धत्यां, व्याकरण अनुवादपद्धत्याम् एषा व्यवस्था नास्ति। एते किं कुर्वन्ति, कण्ठस्थीकरण अपेक्षया बोधशक्ति, अर्थात् छात्रः कथम् अधिकं बोधितुं, नाम तेषां स्मरणे कथम् अधिकः विषयाः भविष्यन्ति, ते सूत्रस्य अर्थं ज्ञात्वा कथं तद् स्वस्य बुद्धेः स्थापयिष्यन्ति, एतस्मिन् विषये एव सः अधिकं प्रयासं कृतवान्। पुनश्च अभ्यासाय अधिकं बलं ददाति। कण्ठस्थीकरणे किं भवति, मुखस्थं करोति सः, केवलं मुखस्थं कृत्वा स्मरणे स्थापयति। किन्तु अनुवादपद्धत्यां छात्रः विषयम् अवगच्छति, पुनः अभ्यासाय अपि सः प्रयासं करोति। प्रायतः पारम्परिकशिक्षा गुरुकुलशिक्षायाः परिवर्तनाय एव एषा व्यवस्था आसीत्। तत्र पुरातनानि उदाहरणानि आसन्, तेषां परिवर्तनमपि अत्र अभवत्। विधिद्वारा प्रारम्भे संस्कृतव्याकरणस्य पाठस्य उदाहरणेन सह व्याख्या भवति। व्याकरणनियमस्य पर्याप्तरूपेण अभ्यासं कारयन्ति, अभ्यासाय अपि नूतनशब्दाः ददाति। अत्र किं भवति, विधिद्वारा अत्र किं भवति, संस्कृतव्याकरणस्य उदाहरणेन सह व्याख्या भवति। प्रारम्भिकसमये उदाहरणेन सह किं भवति, प्रत्येकस्य सूत्रस्य व्याख्या भवति। यथा वयं प्रौढमनोरमा व्याकरणस्य एकम् अंशमस्ति, तस्य पुस्तकस्य वयम् उदाहरणं नेतुं शक्नुमः। तत्र विषयद्वयमेव अस्ति, एकः अस्ति यज्ञदत्तः, अपरः एकः अस्ति देवदत्तः इति। तत्र उदाहरणं किम् अस्ति, पुरातनम् उदाहरणं यज्ञदत्तदेवदत्त एव वार्तालापं तत्रैव अस्ति। गुरुशिष्यवार्तालापे तत्र अस्ति, तत्र उदाहरणरूपेण यज्ञदत्तदेवदत्तस्य नाम अस्ति। किन्तु नूतनविधिद्वारा किं भवति, तस्य उदाहरणस्य व्याख्या भवति, पुनश्च नूतनशब्दान् अपि तत्र ते योजयन्ति। अर्थात् समसामयिकव्यवस्थां दृष्ट्वा तत्र परिवर्तनं कारयन्ति। पुनश्च व्याकरणनियमस्य पर्याप्तरूपेण अभ्यासं कारयन्ति। यावत्पर्यन्तं छात्रः न अवगच्छति तावत्पर्यन्तं तस्य अभ्यासं कारयन्ति। अभ्यासाय नूतनशब्दः अपि ददाति। पुनश्च सः कथं नूतनशब्दान् ज्ञास्यति। यदि कश्चन प्रौढमनोरमा पठति, व्याकरणस्य एकः अंशः अस्ति प्रौढमनोरमा, यदि कदाचित् सः पठति, सः ज्ञातुं शक्नोति तत्र देवदत्त यज्ञदत्तः इति उदाहरणमस्ति। लघुसिद्धान्तकौमुदी अपि सन्धिसूत्रं बोधयितुं तत्र एकम् उदाहरणमस्ति शुद्धि उपास्य इति।
किं तत्र नूतनं शब्दं वयं नेतुं न शक्नुमः वा? तथैव व्याकरण अनुवादपद्धतिमध्ये एतेषां नूतन उदाहरणानां ग्रहणं भवति, तत्र अभ्यासाय अपि अधिकं बलं प्रयच्छति। अनेन छात्राः नूतनशब्दः जानन्ति, तस्य अभ्यासं कुर्वन्ति। अत्र के उत्तमाः गुणाः आसन् पश्यामः। अनया विधया स्थूलतः सूक्ष्मं प्रति, सरलतः कठिनं प्रति, ज्ञाततः अज्ञातं प्रति, तथा च मनोविज्ञानिकनियमान् विषये अपि ध्यानं दीयते। अत्र किमस्ति? स्थूलतः सूक्ष्मं प्रति अर्थात् कठिनतः सरलं प्रति। सामान्य अर्थं भवति अत्र कठिनतः सरलं। स्थूल अस्ति, विशालकाय अस्ति, विशालकायतः सूक्ष्मं प्रति एव नयति। तथैव मनोवैज्ञानिकनियमान् प्रति अधिकं ध्यानं भवति। उदाहरणम् एकम् अहम् अत्र उपस्थापयामि। कष्टम् एकम् उत्तरं नाम सूत्रम् अस्ति। यदि कष्टं सूत्रं व्याकरणस्य वयं प्रारम्भे पाठयामः, छात्राणां बोधनं न भवति। अतः व्याकरण अनुवादपद्धत्यां किम् आसीत्? प्रारम्भिकसमये एकं सरलम् उदाहरणं ददातु। यदि सन्धिविषयं पाठयितुम् इच्छति, प्रारम्भिकसमये स्वरसन्धेः उदाहरणं भवतु। दीर्घवर्णस्य विद्या युक्त आलयः विद्यालयः, अनन्तरम् अन्तिमे स शुद्धि उपास्यं प्रति गच्छति। एतदासीत् सूक्ष्मतः स्थूल सरलतः कठिनं प्रति। अनेन रीत्या एव ते पाठयन्तः आसन्। पुनश्च कठिननियमान् परित्यक्त्वा सरलवर्गीकरणं प्रस्तुतं कुर्वन्ति। पुनः ये कठिनः नियमाः आसन्, तेषाम् अपि ये अत्र सरलतां ते कृतवन्तः। येन छात्राणां बोधने किञ्चित् अधिकं सरलं भविष्यति। स संस्कृतं कठिनम् इति कदापि न धिया, सरलम् इति धिया अग्रे अपि पठितुं सः शक्नोति। कदाचित् प्रश्नाः अपि भवन्ति, अनुवादपद्धत्याः व्याकरण अनुवादपद्धत्याः कः उत्तमगुणः इति अपि प्रश्नः कदाचित् आगच्छति। कश्चन यदि संस्कृत इतरछात्रः अस्ति, सः कथं सरलसूत्रस्य प्रयोगं कृत्वा विषयम् तस्य बोधनं भविष्यति, तदर्थम् अपि अत्र बहुविधाः विकल्पाः सन्ति। अग्रे अस्ति दोषाः। अत्र के दोषाः आसन्? अनया पद्धत्या तु बहु लाभः अभवत् छात्राणां, किन्तु अत्र के दोषाः आसन्? उच्चारणं, गतिः, प्रवाहः, साहित्यस्य अभावः। यदा अनुवादं भवति तदा छात्राणां तथा उच्चारणं न भवति। अत्र किम् अभवत्? यदा अनुवादः प्रारम्भः अभवत्, छात्राणाम् उच्चारणं तथा न अभवत्। पुनश्च शिक्षणे अपि तथा गतिः ते न प्राप्तवन्तः। पुनश्च साहित्यस्य अभावः। अस्माकं व्याकरणशास्त्रे यथा आसन् विषयाः, तदनुगुणमपि साहित्यविषयाः आसन्। किन्तु यदा अत्र व्याकरणस्य अनुवादम् अभवत्, अनन्तरं तदनुगुणमपि साहित्यस्य अनुवादं न आसीत्। अतः साहित्यक्षेत्रे अपि अभावः अत्र दृश्यते स्म। भाषणं तथा च श्रवणस्य तथा विकासः न भवति। अत्र भाषणं पुनश्च श्रवणस्य विकासः न अभवत्। पद्धतिः अनुवादः आसीत्, अतः शिक्षकः मातृभाषा अथवा आङ्ग्लभाषा एव पाठयन् आसीत्। अतः छात्राः संस्कृतेन तथा भाषणं न कुर्वन्तः आसन्। तथैव संस्कृतशब्दानाम् अपि ते अभ्यासं न कुर्वन्तः आसन्। अत्र भाषण पुनश्च श्रवणस्य अपि विकासः छात्राणां न अभवत्। व्याकरण अनुवादस्य उपरि अधिकं बलं ददाति। अत्र इतोपि किम् अभवत्? अनुवादविषये एव तत्र अधिकं ते बलं दत्तवन्तः। अद्यतन विषयमेव एतदासीत्। अस्माकं व्याकरण अनुवादपद्धतिः वा भण्डारकरपद्धतिविषये आशा करोमि भवन्तः सर्वे अपि एतेषु विषयेषु अध्ययनं कृतवन्तः। पुनः वयं मिलामः अग्रिमकक्षासु। तत्र वयम् अन्येषु विषयेषु अपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। नमस्कारः, धन्यवादः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।